वंदे मातरम् जयं भारतम् इति संस्कृतवार्तावाहिन्यां समेषां स्वागतम्। अद्यतनविषयः रूसीययुद्धव्यूहः इति। मस्किरोव्का इति तस्य नाम। मस्किरोव्का रष्यन् वार् स्ट्राटेजी। उक्रेन् देशोपरि रष्या प्रहारः एकस्मात् मासात् पूर्वमारब्धः। अधुनापि युद्धं प्रवर्तते। उभयोः पक्षयोः दौत्यचर्चाः न सफलाः। स्थूलतः पश्यामश्चेत् युद्धं द्विविधं भवति, प्रच्छन्नं प्रत्यक्षं चेति। लोके सर्वेषु युद्धेषु जयापजयो केवलं सैन्यं न निश्चिनोति, किन्तु प्रत्यक्षयुद्धेषु युद्धव्यूहाः अत्यन्तं मुख्यः। युद्धेषु व्यूहरचना न नूतनतया आधुनिकयुगे अद्यतनकाले आविष्कृतः साङ्केतिकः कश्चन विषयः, अपि तु प्राचीनकाले यदा युद्धानि नगरग्रामपरिसरेभ्यो बहुदूरप्रान्तेषु द्वयोः पक्षयोः सैन्ययोः मध्ये प्रवर्तते स्म, तदापि शत्रुपक्षस्य बलाबलानि संविचार्य स्वसैन्यस्य व्यूहरचना क्रियते स्म सेनाधिपतिभिः। उदाहरणरूपेण महाभारतयुद्धे कौरवपाण्डवयोः परस्परव्यूहाः प्रतिव्यूहाः गज रथ तुरग पदातिः इति चतुर्विधसैन्यबलस्य विन्यासाः प्रतिपक्षघातनाय प्रयुज्यन्ते स्म इति वयं सर्वे जानीमः। तेषु केचन प्रसिद्धाः अत्र प्रस्तूयन्ते। सर्वतोमुखव्यूहः, मकरव्यूहः, अर्धचन्द्रव्यूहः। व्यूहस्य आकृतिम् आधारीकृत्य तत्तद्व्यूहस्य नामकरणं कृतं दृश्यते। एतदतिरिच्यापि क्रौञ्चव्यूहः, मकरव्यूहः, कूर्मव्यूहः, त्रिशूलव्यूहः, चक्रव्यूहः, कमल अथवा पद्मव्यूहः, गरुडव्यूहः इति नैके व्यूहाः सन्ति। अत्र अत्यन्तं प्रसिद्धस्तु चक्रव्यूहः एव। एतादृश आकृतौ यदा सैन्यस्य विन्यासः आसीत् तदानीमेव अभिमन्युः बहिरागन्तुं न शक्नोति स्म, तदैव सः हतः इति वयं जानीमः। कालान्तरे युद्धानां स्वरूपम्, आकारः, परिमाणः, प्रयोजनानि बहुधा परिवर्तितानि। यथा युद्धारम्भस्य कारणानि पश्यामश्चेत् स्वसार्वभौमत्वरक्षणाय एतदेव उक्रेन् देशस्य स्वरक्षणाय क्रियमाणः सङ्ग्रामः अधुना यत् प्रवर्तते। प्रतिवेशिनां प्रहारनिवारणाय एतदेव रष्यापक्षस्य वादः। नेटो यदि कदाचित् उक्रेन् देशं स्वीकरोति सदस्यत्वेन, तर्हि रष्यादेशस्य सीमायां शत्रुस्थावराणि निर्मितानि भवन्ति। तत्परिहाराय उक्रेन् तटस्थो भवेत्, अर्थात् उक्रेन् शुड् स्टे न्यूट्रल्। नेटो दलस्य सदस्यता उक्रेन् देशाय मास्तु इति पुतिनस्य वादः। कदाचित् प्रतीकाराय अपि युद्धं क्रियते। भारतेन पाकिस्तानीय उरी प्रदेशे कृतः शस्त्रप्रहारः अर्थात् सर्जिकल् स्ट्रैक्स् अथवा बालाकोटीय उग्रस्थावराणां समूलनाशः इत्यत्र उदाहरणानि भवन्ति। शत्रुदुराक्रमणनिवारणाय लद्दाख् प्रान्ते भारतीयसेनया क्रियमाणः चीनासैनिकानां निर्बन्धः अस्यैव उदाहरणं भवति। एवञ्च उग्राणां प्रवेशनिर्बन्धनाय, शान्तिस्थापनाय कश्मीरेषु आबहोः कालात् प्रवर्तमानः प्रच्छन्नप्रहारः अथवा प्रच्छन्नं युद्धं यदस्ति अस्य समुचितम् उदाहरणं भवति। इतोपि नैकानि कारणानि सन्ति, तत्र न गच्छामः वयं। यथा कारणानि भिन्नानि भवेयुः, तद्वत् युद्धतन्त्राणि अपि भिन्नानि भवन्ति। प्रच्छन्नतया यदा युद्धं प्रवर्तते तदानीं तु आर्थिकप्रतिबन्धनम् इति कश्चन प्रहारः।
कस्यचन देशस्य आर्थिकीं स्थितिं बाधित्वा स देशः यथा तत् स्थिरीकरणाय अर्थात् आर्थिकस्थितेः स्थिरीकरणाय युद्धार्थं नोत्सहते इति अत्र व्यूहः। सङ्गणकीय अन्तर्जालीय निरोधः तन्त्ररूपेण प्रयुज्यते, सैबर् वार् इति यदुच्यते। इदमपि प्रच्छन्नतया एव क्रियते। यद्यपि जनप्रहारः अथवा जनप्राणहानिः अत्र कदाचित् न स्यात् सैबर् वार् मध्ये, तथापि शत्रुदेशस्य विद्युदुत्पादन, विद्या, वैद्य, यातायातव्यवस्थादि प्रकल्पानाम् अन्तर्जालमाध्यमेन दिग्बन्धनं क्रियते। विगतवर्षे इस्रायेल् देशस्य ईरान् देशीय अणुकर्मागारव्यवस्थां संक्षोभयितुं कृतः यत्नः अस्य उदाहरणत्वेन सङ्गच्छते। जीवायुधानि शत्रुदेशेषु रोगाणुना प्रहारः इदं यद्यपि प्रच्छन्नम्, अत्र जननष्टः अनिवार्यः। गतवर्षद्वये निखिले भूमण्डले कोविड्-19 द्वारा विविधदेशेषु चीनया जीवायुधमेव प्रयुक्तमस्ति इति किमु वक्तव्यम्। मुख्यतया इदं प्रच्छन्नयुद्धतन्त्रम् इतोपि नैके आविर्भविष्यन्ति इत्यत्र नास्ति संशयः। प्रत्यक्षे युद्धे अर्थात् अद्यत्वे उक्रेन् देशे प्रवर्तमानसदृशे युद्धे भिन्नानि तन्त्राणि प्रयुज्यन्ते। गोरिल्ला वार्फेर्, अत्र सैनिकाः प्रत्यक्षतया समवस्त्रादिषु अर्थात् इन् द यूनिफार्म्स् न भवन्ति, न वा दृश्यन्ते। ते सामान्यजनेषु सम्मिलिताः भवन्ति। तेषां प्रहारः अनूह्यः अकस्मादिव भवति, येन शत्रुः तत्सम्मुखीकर्तुं समयं न प्राप्नुयात्। अफ्घानिस्ताने बहोः कालात् तादृशयुद्धमेव प्रावर्तितं वर्तते। एवञ्च प्रजासु प्रभुत्वं प्रति विद्रोहजननम्। उक्रेन् देशे रष्या सीमायां डॉन्बास् प्रान्ते उक्रेन् देशाध्यक्षं प्रति उत्पन्नः प्रजाविद्रोहः अनेनैव व्यूहेन कारितः। एवं शत्रुनिर्बन्धनाय आधुनिककाले इमानि तन्त्राणि प्रयुज्यन्ते। तदधुना वयम् अस्माकम् अद्यतनविषयं प्रति तदंशं प्रति गच्छामः वयम्। मस्किरोका इत्यस्य इति कश्चन युद्धव्यूहः। अस्य अर्थः छादनम्, अत्र तु विशेषतया छलेन आवरणम् इति वक्तुं शक्यते। आच्छादनं नाम न केवलं प्रत्यक्षस्य अर्थात् सैन्यस्य सङ्गोपनम्, अपि तु स्वव्यूहस्यापि आवरणं। कथनमेकं करणमन्यत्। एकस्य प्रतिभानम् अन्यत्र अवधानं, विद्रोहेण संक्षोभनं, विप्लवनं, प्रमथनं, विभ्रमोत्पादनं, सम्मोहनं, व्यामोहनम् इति युद्धे सर्वं युक्तम् इति कृत्वा सर्वविधाः छलाः अत्र प्रयुज्यन्ते। द्वितीयवैश्विकयुद्धे तावत् जर्मनीयसेना तदानीन्तन USSR देशे स्टालिन्ग्राड्, लेनिन्ग्राड् पर्यन्तमपि इदं प्रान्तद्वयं स्टालिन्ग्राड्, लेनिन्ग्राड् वस्तुतः अन्तर्भागेषु रष्यायां वर्तते। तथापि एतावत् पर्यन्तं जर्मनीयसेनायाः अन्तः आगमनं सञ्जातं। तथापि रूसीयसेनया न कोऽपि प्रतिरोधः कृतः। किन्तु तदनन्तरं तेषाम् अन्नपानादीनां सैनिकानां, शत्रुसैनिकानां व्यवस्था त्रुटिता। तत् स्थानगतशैत्येनापि नैके जर्मनीयसैनिकाः मृताः। एवम् अनूह्यः निस्तर्क्यः अयं व्यूहः मस्किरोका इति नाम्ना प्रथितः। अनेनैव व्यूहेन जॉर्जिया देशस्य अब्खाज़िया, सौत् ओसेटिया इति भूखण्डद्वये स्वयं शासितमिति तद् प्रान्तम् उद्घोष्य तयोः स्वानुकूलं राष्ट्राध्यक्षरूपेण स्थापितवन्तः रूसीयाः।
1420-तमे वत्सरेपि क्रैमिया प्रान्तेपि सैनिकान् सामाजिकेषु मेलयित्वा अचिरादेव तदाक्रान्तवन्तः विश्वे अग्रराज्यानि तत्र निश्चेष्टिताः सन्तः पश्यन्तो अभवन्। अधुना उक्रेन् देशेपि एतादृशी युक्तिः सन्दृश्यन्ते। अस्यैव मस्किरोव्का इति नाम दत्तं वर्तते। उक्रेन् राजधानीमेव लक्ष्यीकुर्वन्ति रूसीयाः इति प्रतिभानं कल्पयित्वा अन्यमुख्यनगराणाम् आक्रमणं कुर्वन्ति रूसीयसैनिकाः। उपग्रहात् चलचित्रग्रहणावसरे अथवा छायाचित्रग्रहणावसरे सर्वे सैनिकाः एकत्र भवन्ति इति प्रतिभानं भवति, किन्तु तदन्यत्र प्रहारो भवति। वस्तुतः तच्छत्रुं विभ्रंशयितुं कृता व्यवस्था भवेत्। शत्रुदेशीयेषु स्थानिकेषु युद्धे अस्माकं पराजयः निश्चितः इति मिथ्याकथनानां प्रचारेण शत्रोः आत्मबलक्षयं सम्पादयन्ति। अस्य व्यूहस्य अन्तर्गताः अंशाः अत्र बहवो सन्ति। अत्र उदाहरणरूपेण सर्प्रैस्, विस्मयः, छलेन आवरणं भवति, कैमोफ्लाज्, एकत्र सैन्यस्य समावेशः, अपरत्र प्रहारः इत्यपि भवति, आच्छादनं भवति, अनुकरणं भवति, असत्यकथनानां प्रचारः अपि सम्भवति। एतादृशैः युद्धव्यूहैरपि रष्या उक्रेन् देशं पराजयित्वा अस्मिन् पर्याये इत्यस्य प्रश्नस्य कालः समाधानं दद्यात् प्रतीक्षामहे वयं। सर्वेषां स्वस्तिर्भवतु इत्येव आशास्महे। स्वस्ति।